सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। एकदा स्वर्गलोके इन्द्रसभायां सुदमायां ज्ञानविषये चर्चा प्रवृत्ता। तत्र सर्वे अपि स्वीयान् अभिप्रायान् प्राकटयन्। अन्ते इन्द्रः स्वस्य ज्ञानविषये विवरणं कृत्वा मया पठितानि पुस्तकानि सहस्राधिकानि स्युः। किं भवत्सु केनापि एतावत् पठितम् अपि प्रश्नं कृतवान्। तदा सर्वेपि नमस्तकाः अभवन्। तद्दिनादारभ्य चन्द्रः महान् गर्वी जातः। सः कमपि न परिगणयति स्म। भगवान् नारायणः एतं विषयं ज्ञातवान्। सः इन्द्रस्य गर्वं दूरीकर्तुं नारदं स्वर्गलोकं प्रति प्रेषितवान्। देवर्षिः नारदः इन्द्रसभां प्रविष्टवान्। स्वागतं नारदमहर्षे, भवतः आगमनेन अनुगृहीतः अस्मि इति उक्त्वा इन्द्रः तस्य स्वागतं कृतवान्। भवान् तु स्वीयपठनेन अधुना एव श्रेष्ठः अस्ति इति नारदः उक्तवान्। तयोः सम्भाषणावसरे एव तत्र तालग्रन्थानां कश्चन राशिः उद्धृतः। तं ग्रन्थराशिं दृष्ट्वा इन्द्रः आश्चर्यचकितः सन् किमिदितम् इति नारदं पृष्टवान्। एतानि सर्वाणि अपि भवता पठितानि पुस्तकानि नारदः उक्तवान्। नारदस्य वचनं श्रुत्वा इन्द्रः गर्वेण उक्तवान्, आम्, एतावन्ति पुस्तकानि मया पठितानि एव इति। ततः क्षणाभ्यन्तरे स्मेरुपर्वतः एव तेषां पुस्तकानां राशेः अत्रैत्यं वर्धितम् अभवत्। इन्द्रः विस्मयेन राशिमेव दृष्टवान्। तदा नारदः उक्तवान्, पश्यतु इन्द्र, एतानि सर्वाणि भवता पठितानि पुस्तकानि इति। सः पुनः कथनम् अनुवर्तितवान्। ज्ञानम् अनन्तम् अपारश्च तत् महासागरम् इव। भवता पठितानि पुस्तकानि तु तत्र नगरण्यानि एव, पठनीयानि एव पर्वताकारेण सन्ति इति। नारदस्य वचनानि श्रुतवतः इन्द्रस्य गर्वः अपगतः, ज्ञानोदयः च अभूत्। सः सत्यं ज्ञातवान्। ततः नारदस्य पादयोः पतित्वा क्षमां याचितवान् च। इन्द्र, ज्ञानेन नम्रभावः प्राप्तव्यः, न तु गर्वः इति नारदः तम् उपदिष्टवान्। तदारभ्य इन्द्रः कदापि अहं ज्ञानी इति न उक्तवान्।